अथ 36 सर्गः। तत्तु माल्यवतो वाक्यम् हितमुक्तम् दशाननः। न मर्शयति दुष्टात्मा कालस्य वशमागतः। स बद्ध्वा भ्रुकुटिम् वक्त्रे क्रोधस्य वशमागतः। अमर्षात् परिवृत्ताक्षो माल्यवन्तमथाब्रवीत्। हितबुद्ध्या यदहितम् वचः परुषमुच्यते। परपक्षम् प्रविश्यैव नैतच्छ्रोत्रगतम् मम। मानुषम् कृपणम् राममेकम् शाखामृगाश्रयम्। समर्थम् मन्यसे केन त्यक्तम् पित्रावनाश्रयम्। रक्षसामीश्वरम् माम् च देवानाम् च भयङ्करम्। हीनम् माम् मन्यसे केन अहीनम् सर्वविक्रमैः। वीरद्वेषेण वा शङ्के पक्षपातेन वा रिपोः। त्वयाहम् परुषाण्युक्तो परप्रोत्साहनेन वा। प्रभवन्तम् पदस्थम् हि परुषम् कोऽभिभाषते। पण्डितः शास्त्रतत्त्वज्ञो विना प्रोत्साहनेन वा। आनीय च वनात् सीताम् पद्महीनामिव श्रियम्। किमर्थम् प्रतिदास्यामि राघवस्य भयादहम्। वृतम् वानरकोटिभिः ससुग्रीवम् सलक्ष्मणम्। पश्य कैश्चिदहोभिश्च राघवम् निहतम् मया। द्वन्द्वे यस्य न तिष्ठन्ति दैवतान्यपि संयुगे। स कस्माद्रावणो युद्धे भयमाहारयिष्यति। द्विधा भज्येयमप्येवम् ननमेयम् तु कस्यचित्। एष मे सहजो दोषः स्वभावो दुरतिक्रमः। यदि तावत् समुद्रे तु सेतुर्बद्धो यदृच्छया। रामेण विस्मयः कोऽत्र येन ते भयमागतम्। स तु तीर्त्वार्णवम् रामः सह वानरसेनया। प्रतिजानामि ते सत्यम् न जीवन् प्रतियास्यति। एवम् ब्रुवाणम् संरब्धम् रुष्टम् विज्ञाय रावणम्। व्रीडितो माल्यवान् वाक्यम् नोत्तरम् प्रत्यपद्यत। जयाशिषा तु राजानम् वर्धयित्वा यथोचितम्। माल्यवानभ्यनुज्ञातो जगामस्वम् निवेशनम्। रावणस्तु सहामात्यो मन्त्रयित्वा विमृश्य च। लङ्कायास्तु तदा गुप्तिम् कारयामास राक्षसः। व्यादिदेश च पूर्वस्याम् प्रहस्तम् द्वारिराक्षसम्। दक्षिणस्याम् महावीर्यौ महापार्श्वमहोदरौ। पश्चिमायामथ द्वारिपुत्रमिन्द्रजितम् तदा। व्यादिदेशमहामायम् राक्षसैर्बहुभिर्वृतम्। उत्तरस्याम् पुरद्वारि व्यादिश्यशुकसारणौ। स्वयम् चात्र गमिष्यामि मन्त्रिणस्तानुवाचः। राक्षसम् तु विरूपाक्षम् महावीर्यपराक्रमम्। मध्यमे स्थापयद्गुल्मे बहुभिः सह राक्षसैः। एवम् विधानम् लङ्कायाम् कृत्वा राक्षसपुङ्गवः। कृतकृत्यमिवात्मानम् मन्यते कालचोदितः। विसर्जयामास ततः स मन्त्रिणो विधानमाज्ञाप्य पुरस्य पुष्कलम्। जयाशिषा मन्त्रिगणेन पूजितो विवेशसोऽन्तः पुरमृद्धिमन्महत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 36 सर्गः।